सिद्धकुञ्जिकास्तोत्र शिव उवाच शृणु देवी प्रवक्ष्यामि कुञ्जिकास्तोत्रमुत्तमम् एन मन्त्रप्रभावेन चण्डीजापः शुभो भवेत् न कवचम् नार्गलास्तोत्रं कीलकम् न रहस्यकं न सूक्तं नापि ध्यानं च न न्यासो न च वार्चनम् कुञ्जिका पाठमात्रेण दुर्गापाठफलम् लभेत् अतिगुह्यतरम् देवी देवानामपि दुर्लभम् गोपनीयम् प्रयत्नेन नीरीव पार्वती मारणम् मोहनम् वंशम् स्तम्भुनोच्चाटनादिकम् पाठमात्रेण संसिद्धयेत् कुञ्जिकास्त्रोत्रमुत्तमम् अथ मन्त्र ॐ ऐं ह्रीं क्लीं चामुण्डायै विच्छे ॐ ग्लौं हूं क्लीं जू सः ज्वाले ज्वल ज्वल प्रज्वल प्रज्वल ऐं ह्रीं क्लीं चामुण्डायै विच्चे ज्वलं हं सं लं क्षं फट् स्वाहा इति मन्त्रः नमस्ते रुद्ररूपिन्नि नमस्ते मधुमर्दिनी नमः कैटभहारिणि नमस्ते महिषार्दिनी नमस्ते शुम्भहन्त्रे च निशुम्भासुरघातिनी जाग्रतं हि महादेवी जपं सिद्ध कुरुष्व मे एङ्कारि सृष्टिरूपाय ृङ्कारी प्रतिपालिका क्लिङ्कारिकामरूपिणी बीजरूपे नमोऽस्तु ते चामुण्डाचण्डघाती च चा, ऐकारी वरदायिनी विच्छेचाभयदा नित्यं नमस्ते मन्त्ररूपिणी धां धीं धूं धुर्जटे पत्नी वां वीं वूं वागदीश्वरी क्रां क्रीं क्रूं देवी, शां शीं शूं मे शुभङ्करु हूं हु हूङ्काररूपिणी जं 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 भनादिनी भ्रां ह्रीं भ्रूं भैरवीभद्रे भवान् नेते नमो नमः अं कं चं टं तं पं यं शं विं दुं ऐं विं हं जाग्रं धिजाग्रं त्रोटे त्रोटे दीप्तं कुरु कुरु स्वाहा पां पीं पुं पार्वती पूर्णा खां खीं खूं खेचरी तथा सां सीं सुं सप्तशती देव्या मन्त्रसिद्धिं कुरुष्व मे इदं तु कुञ्जिकास्तोत्रम् मन्त्रजागर्ति हेतवे अभक्तेनैव दातव्यं गोपितः पार्वती यस्तु कुञ्जिकया देवीनां सप्तशतीं पठेत न तस्य जायते सिद्धिररण्ये रोदनं यथा श्रीरुद्रायमुले गौरीतन्त्रे शिवपार्वतीसंवादे सिद्धकुञ्जिकास्तोत्रम् सम्पूर्णम् शिव उवाच शृणु देवी प्रवक्ष्यामि कुञ्जिकास्तोत्रमुत्तमम् एन मन्त्रप्रभावेन चण्डीजापः शुभो भवेत् न कवचं नार्गलास्तोत्रं कीलकं न रहस्यकं न सुप्तं नापि ध्यानं च न न्यासो न च वार्चनं कुञ्जिकापाठमात्रेण दुर्गापाठफलं लभेत् अतिगुह्यतरं देवी देवानामपि दुर्लभम् गोपनीयं प्रयत्नेन स्वयोनीरीव पार्वती मारणं मोहनं वंशं स्तम्भुनोच्चाटनादिकं पाठमात्रेण संसिद्धयेत् कुञ्जिकास्तोत्रमुत्तमम् अथ मन्त्रः ऐं ह्रीं क्लीं चामुण्डायै विच्छे ॐ ग्लौं हूं क्लीं जू सः ज्वाले ज्वल ज्वल प्रज्वल प्रज्वल ऐं ह्रीं क्लीं चामुण्डायै विच्चे ज्वलं हं सं लं क्षं फट् स्वाहा इति मन्त्रः नमस्ते रुद्ररूपिन्नी। नमस्ते मधुमर्दिनी नमः कैटभहारिणी नमस्ते महिषार्दिनी नमस्ते शुम्भहन्त्रे च निशुम्भासुरघातिनी जाग्रतं हि महादेवी जपं सिद्ध कुरुष्व मे ऐङ्कारि सृष्टिरूपाय ऋङ्कारी प्रतिपालिका क्लिङ्कारिकामरूपिणी बीजरूपे नमोस्तुते। ते चामुण्डाचण्डघाती च चा। वरदायिनी। विच्चेचाभयदा नित्यं नमस्ते मन्त्ररूपिनी धाम धीम धूम् धुर्जटे पत्नी वां वीं वूं वागदीश्वरी क्रां क्रीं क्रूं कालिका देवी। शीं शूं मे शुभङ्करु हुं हु हूङ्काररूपिणे जं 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 जनादिनी ब्राह्म्रीं भ्रूं भैरवीभद्रे भवान्ेते नमो नमः अं कं चं टं तं पं यं शं विं दुं ऐं विं हं क्षं दिजाग्रं धिजाग्रं त्रोटै त्रोटै दीप्तम् कुरु कुरु स्वाहा पां पीं पुं पूर्णा खां खीं खूं खेचरी तथा सां सीं सुं सप्तशती देव्या मन्त्रसिद्धिम् कुरुष्व मे इदम् तु कुञ्जिकास्तोत्रम् मन्त्रजागर्ति हेतवे अभक्तेनैव दातव्यम् गोपितः पार्वती यस्तु कुञ्जिकया देवीनां सप्तशतीं पठेत न तस्य जायते सिद्धिररण्ये रोदनं यथा श्रीरुद्रायमुले गौरीतन्त्रे शिवपार्वतीसंवादे सिद्धकुञ्जिकास्तोत्रं सम्पूर्णम् ओ शिव उवाच शृणु देवी प्रवक्ष्यामि कुञ्जिकास्तोत्रमुत्तमम् मन्त्रप्रभावेन चण्डीजापः शुभो भवेत् न ना कवचम् नार्गलास्तोत्रम् कीलकं न रहस्यकं न ना सुप्तं नापि ध्यानं च न न्यासो न च कुञ्जिका पाठमात्रेण दुर्गापाठफलम् लभेत् अतिगुह्यतरं देवी देवानामपि दुर्लभम् गोपनीयम् प्रयत्नेन स्वयो नीरीव पार्वती मारणम् मोहनम् वंशम् स्तम्भुनोच्चाटनादिकम् पाठमात्रेण संसिद्धयेत् कुञ्जिकास्तोत्रमुत्तमम् अथ मन्त्र ूं क्लीं जू सः ज्वाले ज्वाले ज्वल ज्वल प्रज्वल प्रज्वल ऐं ह्रीं क्लीं चामुण्डाय विच्चे ज्वलं हं सं लं क्षं फट् स्वाहा इति मन्त्रः नमस्ते रुद्ररूपिणी नमस्ते मधुमर्दिनी नमः कैटबहारिणी नमस्ते महिषार्दिनी नमस्ते शुम्भहन्त्रे च निशुम्भासुरघातिनी जाग्रतं हि महादेवी जपं सिद्ध कुरुष्व मे ऐङ्कारि सृष्टिरूपाय लिङ्कारी प्रतिपालिका क्लिङ्कारिकामरूपिणी बीजरूपे नमोऽस्तु ते चामुण्डाचण्डघाती च चा ऐकारी वरदायिनी विच्चेचाभयदानित्यं नमस्ते मन्त्ररूपिणी धां धीं धूं धुर्जटे पत्नी वां वीं वूं वागदीश्वरी क्रां क्रीं क्रूं कालिकादेवी शां शीं शूं मे शुभङ्करु जं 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 जम्बनादिनी जम जम ब्राम्भ्रीं भैरवी भैरवीभद्रे भवान्ेते नमो नमः अं कं चं टं तं पं यं शं विं दुं ऐं विं हं क्षं दिजाग्रं धिजाग्रं त्रोटे त्रोटे दीप्तम् कुरु कुरु स्वाहा पां पीं पुं पूर्णा, खां खीं खूं खेचरी तथा सां सीं सुं सप्तशती देव्या मन्त्रसिद्धिं कुरुष्व मे इदं तु कुञ्जिकास्तोत्रं मन्त्रजागर्ति हेतवे अभक्तेनैव दातव्यं गोपितः रक्षपार्वती यस्तु कुञ्जिकया देवीनां सप्तशतीं पठेत न तस्य जायते सिद्धिररण्ये रोदनं यथा श्रीरुद्रायमुले गौरीतन्त्रे शिवपार्वतीसंवादे सिद्धकुञ्जिकास्तोत्रम् सम्पूर्णम्